तथा तत्त्वनिलयोऽस्मि कालज्ञो तेजो दीप्तिस्तपप्रियः तापत्रय विनाशी च तपस्वी हृदि संस्थितः दीक्षाप्रदो देववश्यो दीक्षा शक्तिस्वरूपभात् दिवाकरो दीनबन्धुर्धुर्मतिक्षय कारणम् दिव्योदया निदिग्धेव्यो दारिद्र्यदहनस्तथा दुर्भिक्षध्वंसि दश्रेयो दर्शनानन्ददायकः धर्मोद्धारो धर्मनिलयो धनदो धनवर्धनः ज्ञानप्रकटितध्येयो धर्मिको धर्मदर्शकः ज्ञानेश्वरो ज्ञानगम्यो ज्ञानमार्गपरायणः नियमो निष्कलङ्कस्य नियमाश्रितवत्सलः नित्यसत्त्वासितो नित्यो नित्यशुद्धो निरामयः नित्यमुक्तो नित्यबुद्धो नित्यप्रपञ्चो निराश्रयः निर्भेदो नित्यपूज्यश्च निर्भयो नित्यसंस्तुतः निर्विकारो निवृतस्य नित्यनीराजनप्रियः निर्ममो निरहङ्कारो निष्कामो नित्यलस्तथा निर्बोधो नित्यतृप्तस्य